रूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरण कमलेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। हरि ओम श्री राम जय राम श्री राम जय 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 जय। नमो नमः मित्राणि। अद्य पुनः वयम् उपस्थिताः सुवी सिद्धान्तस्य स्पष्टाधिकार विषयिणी चर्चायां। स्पष्टाधिकारे अस्माकं चर्चा यत्र प्रचलति तत्र भुजज्या साधनं कोटिज्यायाः साधनं तस्य प्रथम पादे कथं गणना कर्तव्या द्वितीय पादे च गणना कथं कर्तव्या तत्रैव प्रथम पादे कथं गणना भवेत्। प्रथम पादे भुजज्यायाः कोटिज्यायाः मानं कुत्रस्ति तस्य ज्ञानं कथं भवेत्। यदि वृत्तस्य प्रथम पादे यदि ग्रहस्य मध्यम ग्रहस्य स्थिति स्यात् उच्चात् यदि उच्चात् प्रथमे पादे यदि ग्रहस्य स्थिति स्यात् तदा तदा तस्य गणना कथं कर्तव्या। यदि उच्चात् द्वितीय पादे यदि ग्रहस्य स्थिति स्यात् तदा गणना कथं कर्तव्या। एवमेव तृतीय पादे चतुर्थे पादे यदि ग्रहस्य स्थिति स्यात् तदा गणना कथं कर्तव्या तद्विषये अत्र चर्चा करणीया वर्तते। अयि भो मित्राणि, तर्हि एतस्य ज्ञानाय उपस्थापनाय च मया चित्राणि निर्मितानि वर्तन्ते। एतैः चित्रैः तत्र सम्यक् ज्ञानं भवितुम् अर्हति इति मम विश्वासः। अतः पश्यन्तु एकवारं चित्राणि पश्यन्तु क्रमशः चित्राणि अत्र उपस्थाप्यते। अत्र पश्यन्तु अत्र यद् वृत्तम् अत्र दृश्यते अस्मिन् वृत्ते चत्वारः पादाः प्रथमः द्वितीयः तृतीयः चतुर्थः। अत्र चत्वारः पादाः भवन्ति। अतः प्रथमः पादः द्वितीयः पादः तृतीयः पादः चतुर्थपादः। एतस्य एवमपि कर्तुं शक्यते। प्रथमः पादः द्वितीयः पादः तृतीयः पादः
चतुर्थपादः एवमपि कर्तुं शक्यते। यदि इतः गणना क्रियते, इतः गणना क्रियते, इतः गणना नाम यदि यथा सूर्य सिद्धान्ते यद् चित्रम् उपस्थापितं तद् एकवारम् उपस्थापयामि। कपिलेश्वर टीकायां तत्र मया चिन्तितमासीत् तत्र दोषः अस्ति। वस्तुतः गणनायाः क्रमः उत्तर तस्य आधारेणैव तत्र चित्रस्य निर्माणं भवति। अत्र पश्यन्तु एकवारं चित्रं यथा मया प्रेषितम् अत्र अत्र पश्यन्तु। अत्र प्रथमः द्वितीय तृतीय चतुर्थः पादः यत्र लिखितः तद् समीचीनमेव, परन्तु यत्र चत्वारः संख्या लिख्यते, अत्र चत्वारः संख्या अत्र लिख्यते, अत्र तृतीयः द्वितीयः प्रथमः, तस्य स्थाने चत्वारः यत्र लिखित तथा स्थाने प्रथमः द्वितीय तृतीय चतुर्थः एवमपि कुत्रचित् मया दृष्टम्। अनेन चित्रेण सम्यक् ज्ञानं भवितुमर्हति। अत्र पश्यन्तु, एतद् चित्रं वर्तते, एतद् वृत्तस्य चित्रं वर्तते। अस्मिन् चित्रे चिह्नद्वयं मया स्थापितं। प्रथमं भवति उच्चः, अपरः भवति नीचः। उतार तो ना इसको, क्या करना है, जवान हो, बैठ जाओ। एतद् भवति उच्चः, अपरः भवति नीचः। उच्चात् अग्रिम त्रिराशिषु यदि ग्रहः स्यात्, मध्यम ग्रहः स्यात्, अत्र कुत्रापि ग्रहस्थानम् अस्माभिः लभ्यते। अत्र तदा किं गणना कथं कर्तव्या? अनेन किं भवति, यदि एतद् वृत्तं भवति प्रतिवृत्तं मंद प्रतिवृत्तम्। अत्र पश्यन्तु, मंद प्रतिवृत्तम्। यदि एतद् मंद प्रतिवृत्तम् अस्ति, मंद प्रतिवृत्ते अत्र उ स्थाने कः स्थानं भवति, कस्य स्थानम् अस्ति? सुधीश महोदय, यदि तर्हि उच्च स्थानं तु अस्ति एव, परन्तु कस्य उच्च स्थानम् अस्ति? कस्य? इदानीं सूर्यस्य गणना चेत् सूर्यस्य उच्चस्थानम्। आम्, समीचीनं। यदि सूर्यस्य गणना क्रियते चेत् तदा सूर्यस्य उच्चस्थानं, यदि चन्द्रस्य गणना क्रियते तदा चन्द्रस्य उच्चस्थानं, अन्येषां ग्रहाणां कृते गणना क्रियते चेत् तदा अन्येषाम् उच्चस्थानम्। अत्र यदि उच्चस्थानम् एतद् वर्तते, एतद् उच्चस्थानम् अस्ति सूर्यस्य चन्द्रस्य वा भौमस्य, तर्हि उच्चमपि द्विविधा उच्चस्थानं द्विविधं भवति। तर्हि प्रथमं भवति मन्दप्रतिवृत्तं, मन्दप्रतिवृत्ते उच्चस्थानं भवति मन्दोच्चः। यदि अत्र यदि शीघ्रोच्चं स्वीकुर्मः, शीघ्रप्रतिवृत्तम्, अत्र उच्च नाम मंदोच्चः। लाइट लगा दो ना इधर से। अत्र भवति शीघ्रप्रतिवृत्तम्। अत्र भवति मन्दप्रतिवृत्तम्, अत्र भवति शीघ्रप्रतिवृत्तम्। शीघ्रप्रतिवृत्ते शीघ्रोच्चस्थानं, मन्दप्रतिवृत्ते मन्दोच्चस्थानं। मन्दोच्चः यदि स्थानं शब्दः युज्यते चेत् तदा शीघ्रोच्चं मन्दो
यदि स्थानं शब्दः न संयोज्यते तदा मन्दोच्चः शीघ्रोच्चः एवं। अत्र पश्यन्तु, अत्र मन्दोच्चः इति अस्माभिः स्वीकृतः। अत्र सूर्यस्य स्थितिः अत्र अस्ति। अनेन किं ज्ञायते, वास्तविक स्थितिः अत्र विद्यते। तदा उच्चात् ग्रहयोः अन्तरमस्ति। अत्र पश्यन्तु, एतावत् अन्तरमस्ति चापात्मकम्। पश्यन्तु, तदा एषः भवति चापः। चापः नाम हयसन्धिने अपि अस्माभिः श्रुतं। तदा मन्दोच्चः ऋणं मध्यमगरः बराबर मंद केंद्रम। पश्यन्तु ध्यानेन, मंदोच्चात् यदि मध्यम ग्रह विशोध्यते तदा मंद केंद्रम भवति। एवमेव शीघ्रोच्चात् अपि क्रियते। कथं? शीघ्रोच्चः ऋणं मध्यमगरः तदा किं भवति? तदा भवति शीघ्रकेन्द्र। अत्र केन्द्रं द्विविधम्। अत्र पश्यन्तु, केन्द्रं दृश्यते न वा? केन्द्रं केन्द्रं द्विविधम्। शीघ्रोच्च केन्द्रम, मंदोच्च केन्द्रम। केन्द्रम द्विविधम, मंदोच्च केन्द्रम, शीघ्रोच्च केन्द्रं च। शीघ्रोच्च केन्द्राणि केषां केषां ग्रहाणां शीघ्रोच्च केन्द्राणि भवन्ति? पंचतारा ग्रहाणां। पंचताराणां पंचताराणाम् इत्युक्ते भौमादि पंचताराणां, भौमादिदीनां पंचताराणां शीघ्रोच्च केन्द्रं भवति। यतोहि तेषां कृते केवल तत्र तेषां कृते केवल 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 संस्कारः न भवति। तेषां कृते द्वौ संस्कारौ भवतः। द्वौ संस्कारौ नाम शीघ्रोच्च संस्कारः अपि तेषां कृते क्रियते, मंदोच्च संस्कारः अपि। अतः केवल पंचग्रहाणां केवल केवल भौमादि पंचताराग्रहाणां कृते पंचतारा इति संज्ञा। यदि तेषां कृते शीघ्रोच्च संस्कारः क्रियते अतः शीघ्रकेन्द्रं तेषां कृते आनयनीयते। परन्तु सूर्यस्य कृते चन्द्रस्य कृते शीघ्रोच्चं न भवति। तेषां कृते तु तयोः सूर्यचन्द्रयोः कृते केवल मंदोच्चः एव। परन्तु मंदोच्चः अन्येषां पंचताराग्रहाणां कृते अपि भवति। अतः मंदकेन्द्रं मंदकेन्द्रं मंदोच्चस्य केन्द्रं मंदकेन्द्रं केषां भवति? मंदकेन्द्रं भवति सूर्यादि सप्तग्रहाणां मंदकेन्द्रं भवति। अत्र पश्यन्तु अयि भौमत्तानि, शीघ्रोच्च केन्द्रं शीघ्रोच्च भवति पंचताराग्रहाणां, परन्तु मंदोच्च भवति
सूर्यादि सप्तग्रहाणां कृते। अतः सप्तग्रहाणां कृते मन्दकेन्द्रं साधनीयमेव। पुनः एकवारं सूर्यादिग्रहाणां कृते सप्तग्रहाणां कृते मन्दकेन्द्रं किमर्थं यतो हि सूर्यादि सप्तग्रहाणां कृते मन्दोच्च स्थानं भवत्येव। अतः मन्दकेन्द्रस्य आनयनं भवति एव सप्तग्रहाणां। परन्तु तदपेक्षया शीघ्रोच्च स्थानं भवति केवल पंचताराग्रहाणाम्। अतः शीघ्रकेन्द्रं भौमादि पंचताराग्रहाणां कृते भवत्येव। अतः तस्य आनयनं कथं भवेत् इति उपस्थापयामि। अत्र पश्यन्तु, यदि प्रथमपादे नाम उच्चात् त्रिभा अभ्यन्तरे यदि मध्यम ग्रह स्यात् वा स्पष्ट ग्रह स्यात्, अत्र इति मन्दप्रतिवृत्तं भवति चेत् तदा गणना पृथक्। यदि एतत् क्रान्तिवृत्तं स्वीकुर्मः, क्रान्तिवृत्तं तयोः अन्तरं किम्? अत्र प्रतिवृत्त क्रान्तिवृत्तम् अनयोः अन्तरं किम्? आचार्याः, सुदेश जी। तद् मन्दकेन्द्रं न न न, अत्र प्रतिवृत्तम् अपि मया स्थापितं, क्रान्तिवृत्तम् अपि स्थापितम्। आमाम्। अत्र अनयोः अन्तरं किम्? अस्तु आचार्य, अवगम्यते न वा? तद् यत्र तस्य अन्तरं यद् भवति तावदेव क्रान्तिवृत्त प्रतिवृत्तयोः अन्तरं। क्रान्तिवृत्त प्रतिवृत्त फलज्या अनयोः वृत्तयोः अन्तरम्। अनयोः वृत्तयोः अन्तरं भवति इतः आरभ्य एतावत् पर्यन्तं। केन्द्रयोः अन्तरम् अस्ति, इतः आरभ्य एतावत् भवति परम अन्तरम्। परम अन्तरं भवति एतावत् फलं। यदि क्रान्ति प्रतिवृत्ते ग्रह अत्र अस्ति, क्रान्तिवृत्ते ग्रह यदि अत्र अस्ति, तदा अनयोः मध्ये परम अन्तरं भवति, एतावत् अन्तरं भवति, एतावत् परम अन्तरम्। तदा एतस्य एव संज्ञा भवति। यदि एतद् भवति मन्दप्रतिवृत्तम्, एतद् भवति क्रान्तिवृत्तं, तदा अनयोः अन्तरं भवति, अनयोः मध्ये अन्तरं भवति मन्दान्तफलज्या। यदि एतद् वृत्तं भवति, यतो हि प्रतिवृत्तद्वयं, शीघ्रप्रतिवृत्तमपि भवति, मन्दप्रतिवृत्तमपि भवति। यदि एतद् भवति शीघ्रप्रतिवृत्तं, यदि ये शीघ्रप्रतिवृत्त है तो शीघ्र प्रतिवृत्त का और क्रांतिवृत्त का अंतर ही शीघ्रांत्य फलज्जा कहलाएगा। अब ये अंतर को क्या नाम दिया? ये अंतर दो प्रकार का हो सकता है। प्रथम भवति मंदांत्य फलज्जा, यदि ना दिखे तो बता देना। अब द्वितीय भवति शीघ्रांत्य फलज्जा। अत्र पश्यन्तु, मंदांत्य फलज्जा, शीघ्रांत्य फलज्जा। यदि एतद् वृत्तं भवति मंद प्रतिवृत्तं, तदा मंदप्रतिवृत्तीय ग्रह क्रांतिवृत्तीय ग्रह अनयोः अन्तरं भवति मंदान्त्य फलज्जा। यदि एतद् भवति, एतद् वृत्तं भवति शीघ्रप्रतिवृत्तं, तदा शीघ्रप्रतिवृत्तीय ग्रह क्रांतिवृत्तीय ग्रह अनयोः अन्तरं भवति शीघ्रान्त्य फलज्जा।
ये अत्र पश्यन्तु एकवारं पुनः आगच्छामः भुजिज्यायाः कोटिज्यायाः साधनाय पुनः एकवारं तत्र आगच्छामः। आरम्भात् मया उपस्थाप्यते अत्र पश्यन्तु सर्वादौ वृत्तं निर्मीयते एतद् वृत्तं भवति क्रान्तिवृत्तम् एतद् वृत्तं भवति क्रान्तिवृत्तम् एतद् वृत्तं भवति क्रान्तिवृत्तम् क्रान्तिवृत्ते अत्र भवति ग्रहस्थानम् ग्रहस्थानं नाम अत्र किमस्ति ग्रहस्थानं नाम मध्यम ग्रहस्थानम् अत्र मध्यम ग्रहस्थानं तदा उच्चस्थानम् अत्र अस्ति अत्र भवति मध्यम ग्रहस्थानम् अनयोः अन्तरं किम् अनयोः अन्तरं नाम केन्द्रम् एतद् भवति केन्द्रम् यदि एतद् स्थानम् अस्ति मन्दोच्चस्य एतद् स्थानं वर्तते मध्यम ग्रहस्य तदा तदा किं क्रियते तदा मन्दोच्चात् मध्यम ग्रह यावत् अन्तरं भवति केन्द्रं तस्य संज्ञा भवति मन्दकेन्द्रम् इति स्पष्टतया पुनः पश्यन्तु एकवारम् एतद् वृत्तं मया अस्माभिः कल्प्यते क्रान्तिवृत्तम् क्रान्तिवृत्ते उच्चः भवति नीचः अपि क्रान्तिवृत्ते अपि भवति मन्दप्रतिवृत्ते अपि भवति यथा अत्र पश्यन्तु उच्चः अत्र उ डैश अत्र नीचः अत्र नी डैश किमर्थम् उ नाम उच्चः क्रान्तिवृत्ते सर्वाधिक दूरतमं स्थानं भूकेन्द्रात् अत्र भवति भूकेन्द्रम् भूकेन्द्रात् दूरतमं लार्जेस्ट डिफरेंस भवति एतत् भूकेन्द्रात् दूर यतो हि भूकेन्द्रात् वास्तविक ग्रहस्य स्थानं यदा भवति तयोः भूकेन्द्र वास्तविक ग्रहयोः सूत्रं क्रियते एतद् सूत्रम् अत्र स्पृशति इतः आरभ्य एतावत् पर्यन्तं गच्छति तदा किं भवति एतद् स्थानं वर्तते उच्चस्थानं यतो हि भूकेन्द्रात् दूरतमं वर्तते लार्जेस्ट डिफरेंस बिटवीन द भूकेन्द्रम जियो सेंटर टू उच्चस्थानम् एवं भूकेन्द्रात् नी पर्यन्तम् एतावत् अन्तरमस्ति एतावत् अन्तरमस्ति एतावत् इतः आरभ्य एतावत् पर्यन्तम् अत्र समानान्तररेखा मया उपस्थाप्यते एतावत् अन्तरमस्ति एतद् भवति नीचः अत्र नीचस्थानं यतो हि वास्तविकग्रहः प्रतिवृत्ते एव परन्तु अस्माभिः गणना कुत्र क्रियन्ते क्रान्तिवृत्ते अतः क्रान्तिवृत्ते उच्चस्थानम् अत्र नीचस्थानम् अत्र अतः ऊ डैश किं भवति नी डैश किं भवति ऊ डैश भवति क्रान्तिवृत्तीय उच्चः नी डैश किं भवति क्रान्तिवृत्तीय नीचः स्थानमपि योजनीयं स्थानं यदि स्थानं योज्यते चेत् तदा विसर्गः नास्ति संयुक्तपदं भवति उच्चस्थानं नीचस्थानम् अत्र डैश ऊ डैश नी डैश किमस्ति ऊ डैश नी डैश अस्ति क्रान्तिवृत्तीय उच्चस्थानं नी भवति क्रान्तिवृत्तीय नीचस्थानम् अग्रे अत्र ऊ नी किमस्ति ऊ अस्ति दृश्यते इसमें देखते रहना ठीक दिख रहा है यदि यदि ना दिखे तो फिर कहना इतोपि
अब वो कहते हैं कि जब अपना ही चेहरा काला हो तो दर्पण का क्या दोष है। अब मैंने उसका ब्राइटनेस कम किया था, अब मुझे लग रहा था कि ठीक नहीं दिखाई दे रहा। अभी देखिए शायद पहले से स्पष्ट है। ऊ और नी अत्र स्थानद्वयम्। ऊ ऊ अत्र ऊ शब्दः प्रतिवित्ते प्रति प्रतिवित्ते उच्चः प्रतिवित्ते नीचः इतोपि एतस्य परिभाषा पृथक् भवति। उच्चः कः? उच्चः भवति भूकेन्द्रात् दूरतमं स्थानं। तमं दूरतमं स्थानं। नीचः कः? भूकेन्द्रात् समीपतमं अस्तु। उच्चः नाम भूकेन्द्रात् दूरतमं स्थानं, नीचः भवति भूकेन्द्रात् समीपतमं स्थानम्। अत्र विशेषणमपि दातव्यम्। विशेषणं नाम उच्चः द्विविधः भवति, मंद शीघ्रश्च। नीचापि मंद शीघ्रश्च। यदि मंद प्रत्युत्ते पश्यामः तदा मंद प्रत्युत्ते भूकेन्द्रात् दूरतमं स्थानम् उच्चः, उच्चः द्विविधः मंद शीघ्रश्च। अत्रापि नीचः अपि द्विविधः। अत्र पश्यन्तु, अत्र बहूनां प्रश्नानां समाधानम् अत्र अस्माभिः प्राप्यते। ऊचः कः, उच्चः कः, नीचः कः। उच्चः भवति भूकेन्द्रात् दूरतमं स्थानं। भूकेन्द्रम् अस्माभिः भूसापेक्षद्वारा क्रान्तिवृत्तस्य निर्माणं क्रियते। अस्मिन्नेव वृत्ते गणना अस्माभिः कृते। अरे भाई, गणना इसी में करते हैं, हमारी उपपात नहीं है कि प्रतिवृत्त में जाके गणना कर सके, क्योंकि वास्तविक ग्रह वस्तुतः प्रतिवृत्ते भ्रमति, क्रांतिवृत्ते न भवति। यदि ग्रह सूर्य तो क्रांतिवृत्ते भ्रमति मन्ये, परंतु अन्य ग्रह तो स्वस्व मंडले भ्रमन्ति, परंतु तस्य आरोपः अत्र क्रियते। आरोपः, तर्हि आरोपः करणेन दोषः अपि भवति। किसी पे इल्जाम लगाना आसान नहीं है, दोष लगता है। तस्य दोषस्य परिमार्जनाय संस्काराः अग्रे वक्ष्यन्ति। अतः दोषं संस्थाप्य गुणान् प्रकाशनार्थं दोषाः अत्र स्थाप्यन्ते। गुणान् प्रकाशाय, ग्रहाणां वास्तविक स्थिति विज्ञानाय तदा एषा प्रक्रिया अनुपालनीया। अत्र पश्यन्तु, सर्वादौ उच्च नाम भूकेन्द्रात् दूरतमं स्थानम् उच्चः, नीचः नाम भूकेन्द्रात् समीपतमं स्थानं नीचः। तदा उच्चः द्विविधः।
शीघ्रोच्चः मंदोच्चश्च। यदि शीघ्रकंदे पश्यामः तमं स्थानमस्ति नीचः शीघ्रनीचः शीघ्रोच्चः शीघ्रनीचः एवमेव मंदप्रतिवित्ते भूकेन्द्रात् दूरतमं स्थानमस्ति मंदोच्चः। मंदप्रतिवित्ते भूकेन्द्रात् समीपतमं स्थानमस्ति मंदनीचः। एवमेव प्रकारेण मंदोच्च शीघ्रोच्चस्य ज्ञानम् एवमेव प्रकारेण शीघ्रनीचः मंदनीचः तस्य ज्ञानं भवितुमर्हति। यदि अस्माभिः अस्माकं पार्श्वे उच्चस्य ज्ञानमस्ति नीचस्य ज्ञानमस्ति, शीघ्रोच्च मंदोच्चस्य ज्ञानमस्ति, मंद उच्चस्य मंदोच्चस्य शीघ्रोच्चस्य मंदोच्चस्य मंदनीचः तस्य ज्ञानं भवति। तदेव एषा प्रक्रिया अनुपालने वयं क्षमाः भवामः। यदि उच्चस्य ज्ञानं नास्ति, उच्चः कति विधः तस्य ज्ञानं नास्ति, उच्चः कस्मिन् वित्ते अस्ति तस्य ज्ञानं नास्ति, तदा एतस्य प्रयोजनमेव नास्ति। एतस्य साधनं कर्तुं न शक्नुमः। अरे भाई, जब आपको पता ही नहीं होगा, प्रतिवित्त दो प्रकार का है, मंद प्रतिवित्त है, शीघ्र प्रतिवित्त है। आपको पता नहीं होगा उच्च दो प्रकार का है, मंदोच्च है, शीघ्रोच्च है, तो आप कैसे गणना करेंगे? गणना कर ही नहीं पाएंगे। क्यों? उच्च ही आधार है भैया, इस संसार का आधार उच्च है। किसी के लिए उच्च कुछ है, किसी के लिए कुछ कुछ उच्च है। एक यदि धावक है तो धावक के लिए उच्च ओलंपिक मेडल है, और वही खेत में काम करने वाले के लिए वो कृषि कृषि करने के लिए जो जो कार्य हैं वही उच्च हैं उसके लिए। या उस फसल को अच्छे से अच्छा, अधिक से अधिक प्राप्त कर सके वही उसके लिए उच्च है। या उसका दाम बढ़िया प्राप्त कर सके वही उसके लिए उच्च है। जैसे एमएसपी के लिए किसान बहुत सारे नींद हराम किए थे बीजेपी की, और दिल्ली में बहुत सारे लोग बैठे थे। अब तो खैर बहुत हट गए हैं, बदगलाए हैं, या सभी को कह नहीं सकते, हम सभी बदगलाए गए हैं। केचन केचन लुण्ठकाः केचन केचन पीड़िताः अपि सन्ति तत्र। अस्तु, अब यहाँ क्या है, यहाँ मंदोच्च और शीघ्रोच्च दोनों का स्थापन करके दिखा दिया। क्योंकि ये प्रतिवित्त जो हमने माना, यदि इसको शीघ्र मान लिया तो शीघ्रोच्च और शीघ्र नीच होगा। यदि इसी प्रतिवित्त को हमने मंद मान लिया तो मंदोच्च और शीघ्र प्रतिवित्त होगा। अब देखो, अलग अलग दोनों को एक साथ दिखाएंगे, दोनों को एक साथ दिखाने का प्रयास भी करेंगे, परंतु पहले इसके टूल टूल हमको पता हो। साधनस्य ज्ञानं भवेत्। एतद् साधनं वर्तते, एतस्य प्रयोगः कथं क्रियते तद् अग्रे वक्ष्यामि। सर्वादौ साधनस्य ज्ञानं क्रियते। साधनं कथं? साधनं भवति, प्रथमं साधनं भवति उच्चः शीघ्रोच्चः मंदोच्चः प्रथम साधनम्। यतो हि केन्द्रस्य ज्ञानाय केन्द्रस्य ज्ञानाय उच्चः अपेक्षितः, मंद केन्द्रस्य ज्ञानाय मंदोच्चः अपेक्षितः, शीघ्र केन्द्रस्य ज्ञानाय शीघ्रोच्चः अपेक्षितः। अतः पश्यन्तु, शीघ्रोच्चस्य ज्ञानाय शीघ्र केन्द्रस्य ज्ञानाय शीघ्रोच्चः अपेक्षितः, मंद केन्द्रस्य ज्ञानाय मंदोच्चः अपेक्षितः। किमर्थं? सूत्रे किमस्ति? ग्रहं संशोध्य मंदोच्चात्, ग्रह संशोध्यम मंदोच्चात् ग्रह नाम अत्र ग्रह शब्द मध्यम ग्रह से कृते युक्तः प्रयुक्तः। मंदोच्चात् मध्यम ग्रह विशोध्यते। मध्यम ग्रह कः? अत्र लिखामि। मध्यम ग्रह कः? मध्यम ग्रह कः?
आहर्गण अनुपातेन आहर्गणानुपातेन साधितः ग्रह मध्यम ग्रह भवति। एषा परिभाषा। आहर्गण अनुपातेन, आहर्गण के द्वारा, उसके अनुपात से साधन किया हुआ ग्रह, यानी आहर्गण की संख्या मिली थी, उस संख्या से हमने ये पता लगा लिया था कि कहाँ है भैया मध्यम ग्रह। तो फिर मध्यम ग्रह का साधन हमने जब कर दिया, तो मध्यम ग्रह हमारे पास है उच्चः अपि अस्माकं पार्श्वे अस्ति, मंदोच्चः शीघ्रोच्चः अस्माकं पार्श्वे अस्ति, मध्यम ग्रह अपि अस्माकं पार्श्वे अस्ति। तदा किं कर्तव्यं? मंदोच्चात् मध्यम ग्रह विशोध्यते, मंदोच्चात् मध्यम ग्रह विशोध्यते, तदा अंतरं भवति मंद केंद्रम्। एवमेव अत्रापि शीघ्रोच्चात् मध्यम ग्रह विशोध्यते, तदा अंतरं भवति शीघ्र केंद्रम्। अनेन प्रकारेण शीघ्र केंद्रस्य मंद केंद्रस्य ज्ञानं भवितुमर्हति। यदि एतद् वृत्तं भवति शीघ्र प्रतिवृत्तं, तदा अस्मिन् उ नामक स्थानं भवति उच्चः, नी नामक स्थानम् अस्ति नीचः इत्युक्ते शीघ्रोच्च स्थानं, शीघ्र नीच स्थानम्। एवमेव यदि एतद् वृत्तं भवति मंद प्रतिवृत्तं, मंद प्रतिवे भवति मंदोच्च स्थानं, मंद नीच स्थानं। स्पष्टम्? तदा किं क्रियते? यदि शीघ्र केंद्र से आनयनम कर्तव्यम, यदि हमको शीघ्र केंद्र चाहिए तो क्या करना पड़ेगा? दो चीज हमारे पास क्या होनी चाहिए? शीघ्रोच्च नामक स्थानम, मध्यम ग्रह नामक स्थानम। अत्र कुत्रापि भवति मध्यम ग्रह। यदि मंद केंद्र से ज्ञानम क्रियते चेत, तदा किम अपेक्षितम? मंदोच्चः अपेक्षितः, मध्यम ग्रह अपेक्षितः। मंदोच्चः कहा? मंद प्रतिवित्ते, मंद प्रतिवित्ते सर्वाधिक दूरतमं स्थानमस्ति मंदोच्चः। अत्र अस्माभिः दृष्टमेव। किम् उच्च स्थानम् अत्र अस्ति, मंदोच्च स्थानम्। स्थानम् नाम राशि अंश कला विकलायाम अस्ति स्थानम्। अरे भाई, स्थान कहने से ये नहीं है कि कुछ, स्थान कहने का मतलब इस राशि अंश कला विकला पे ये कहा। यथा सूर्यस्य मिथुन राशौ अष्टादश अंशे सूर्यस्य उच्चः मंदोच्चः, एवमेव अन्येषां ग्रहाणामपि भवति। तद्मानानि अपि मया उपस्थापयामि। अत्र पश्यन्तु एव, उपस्थापयामि इत्यनेन एव कार्यं न प्रचलति, तस्य उपस्थापनमपि करोमि। वस्तुतः मया चित्रं प्रेषितं, परन्तु ये न दृष्टं तेषां कृते अपेक्षितः। एतद् चित्रं मया प्रेषितं तद् महत्वपूर्णं वर्तते। ये गृहे कार्यं कुर्वन्ति तेषां कृते सम्यक् ज्ञानं भवति। ये गृहे कार्यं न भवन्ति तेषां कृते तथा ज्ञानं नास्ति। अत्र पश्यन्तु, अत्र पश्यन्तु, एतदेव पश्यन्तु। मंदोच्च स्थानानि अत्र समेषां ग्रहाणाम्। ये देखो भाई, उच्च के स्थान बता दिए, ये मंदोच्च के सबके। ये तो ही सूर्यादारभ्य शनि पर्यन्तं समेषां ग्रहाणाम् उच्च स्थानं भवन्ति। अतः अत्र पश्यन्तु, मिथुन राशौ सप्तदश अंशाः, सप्तकलाः, द्विचत्वारिंशत् विकलाः। एतद् मानम् अस्ति सूर्यस्य मंदोच्चस्य, यतोहि सूर्यस्य शीघ्रोच्चं नास्ति। एवमेव चन्द्रस्य शीघ्रोच्चं भवति, मंदोच्चं भवति। कर्क राशौ पंचविंशति अंशे नवकला, त्रयोविंशति विकला। एतद् मानमस्ति चन्द्रस्य मंदोच्चस्य। एवमेव भौमस्य मंदोच्चमानमस्ति सिंहराशौ 10 अंशे द्विकलायां 49 विकलायाम्। एवमेव मंदोच्च स्थानानि। एतत् चित्रं मया प्रेषितं समूहे। इतोपि
शीघ्रोच्च स्थानानि अत्र मया प्रेषितानि। तर्हि शीघ्रोच्च स्थानं सूर्यचन्द्रयोः न भवति, अतः तयोः सूर्यचन्द्रयोः शीघ्रोच्चम् अत्र मया न उपस्थापितम्। शीघ्रोच्च स्थानम् अत्र मया न उपस्थापितम्। किमर्थं न उपस्थापितम्? किमर्थं न उपस्थापितम्? यतोहि अत्र भौमः, बुधः, गुरु, शुक्रः, शनि एतेषां पञ्चताराग्रहाणां कृते शीघ्रोच्चस्थानानि भवन्ति, न तु सूर्यचन्द्रयोः कृते। सूर्यचन्द्रयोः कृते उच्चस्थानं तु अस्ति, परन्तु केवलं मन्दोच्चस्थानं। परन्तु पञ्चताराग्रहाणां कृते शीघ्रोच्चमपि भवति, मन्दोच्चमपि भवति, अतः तेषां कृते पृथक् व्यवस्था। अत्र पश्यन्तु, एतानि मानानि भवन्ति पातानां स्थानानि। पातानां चन्द्रस्य आरभ्य शनिपर्यन्तं, यतोहि सूर्यस्य पाता नास्ति। क्रान्तिवृत्तेन सह चन्द्रविमण्डलस्य पूर्वीपातः यः भवति, यानि पातानि अत्र उपस्थापितानि तानि सर्वाणि एव भवन्ति पूर्वीपातः। पश्चिमीपातस्य अत्र उपस्थापनं न कृतम्। अरे भाई, ये जो पात दिया है चंद्रमा का, ये राहु है, मंगल का राहु है, बुध का राहु है, गुरु का राहु है, शुक्र का, शनि का, ये पूर्वी पात हैं केवल। पश्चिमी पात यदि जानने हैं तो 6 राशि इसमें जोड़नी पड़ेगी। चंद्रस्य केतुवाय षड राशि योजनेन अत्र कन्या राशौ पंचविंशति अंशे त्रयस्त्रिंशत् कला सप्तविकलायां चंद्रः भौमः भवति। कुंभ राशौ एकोनविंशति अंशे षट्पञ्चाशत् कला द्विपञ्चाशत् विकलायां भौमः। अत्र भौमः अपि भौमस्य राहु, भौमस्य पूर्वीपातः पश्चिमीपाताय षड् राशि योज्यते। अत्र 10 इत्यस्मिन् संख्यायां षड् योजनेन भवति। षोडश नाम 12 राशि विशोधनेन 4, अर्थात् सिंहराशौ सिंहराशौ अत्र भौमस्य पश्यन्तु, भौमस्य पातः पूर्वीपातः भवति। कुम्भराशौ 19 अंश 19 अंशे 19 अंशे 19 अंशे षट्पञ्चाशत् कला द्विपञ्चाशत् विकला। अत्र षड् राशि योजनेन भवति। सिंहराशौ 19 अंशे षट्पञ्चाशत् कला द्विपञ्चाशत् विकला। अत्र एक विषय ध्यानेन श्रोतव्यम्। यदि पूर्वीपातः अस्माभिः प्राप्तः षड् राशि योजने तस्य भवति। सूर्यस्य पूर्वीपातः राहु, पश्चिमीपातः केतु भवति, परन्तु अन्येषां ग्रहाणां कृते पूर्वीपातः पश्चिमीपातः वा भौमस्य पूर्वीपातः भौमस्य पश्चिमीपातः, एवमेव बुधस्य पूर्वीपातः पश्चिमीपातः एव तस्य संज्ञा दीयते। एवमेव प्रकारेण अन्येषां ग्रहाणामपि अत्र पूर्वीपातानां स्थानानि कुत्र भवन्ति तानि अत्र उपस्थापितानि। कदा कदा कालः अपि दीयते। अत्र पश्यन्तु, 1936 शालिवाहन शक वर्षे, शालिवाहन शके अष्टसप्तति योजनेन संख्या 2014 का है, 2014। यतोहि अत्र किं भवति, 1936 इत्यस्मिन् यदि अष्टसप्तति योज्यते तदा मानं भवति 2014, अर्थात वर्ष भवति 2014। तस्मिन् दिने शालिवाहन शक वर्तते। षट्त्रिंशताधिक ऊनविंशति शताब्दी
भवति शालिवाहन शतवर्षम्। तदा अस्मिन् वर्षे आषाढ़ शुक्लस्य षष्ठम्यां गुरुवासरे लंकादेशे अर्धरात्रिकालिकाः आहर्गण अत्र उपस्थापितः 1868-8376। एतद् भवति युगादिमानम्। युगादीनां कलयुगादितः एतावत् दिनानि व्यतीतानि। अतः आहर्गण द्वारा साधितः मध्यम ग्रह मंदोच्च ग्रह शीघ्रोच्च पातानामत्र साधनम् उपस्थापितम्। अतः एतेषां क्रमशः टिप्पणी पुस्तिकायां लेखनीयम्। यदि लिख्यते चेत् तदा अस्माकं कृते उपकाराय। तर्हि एतान् अपि श्रद्धाञ्जलिं विज्ञापयामः। एतेषामपि एते वर्तन्ते कौशलदत्त शर्मा। एते विद्वान् वर्तते, ज्योतिषस्य मर्मज्ञाः एते। तेषां पितृपादानां गोल तत्र तत्र तेषां गोलोकगमनं जातं। तर्हि देवोत्थानी एकादश्यायां तेषां ते दिवङ्गताः, ते गताः। तदा तेषां चरणारविन्दयोः प्रणामाञ्जलिं निवेदयामि। एतेषां कृते केवल 30 उपनिमेषाय 30 सेकेण्ड् तस्य कृते मौनं धारयामः। तेषां शान्त्यर्थं, तेषां कल्याणाय। तर्हि 30 उपनिमेषानां 30 सेकेण्ड् कृते मौनं धारयामः। ओम। अत्र पश्यन्तु मित्राणि, अत्र मध्यम यथा मया अत्र प्रदर्शितः पंचताराग्रहाणां कृते साधनाय उपकरणानां क्रमः। उपकरण नाम साधनम्। अहर्गण साधनम् अपेक्षितम्। अहर्गण किं भवति? सृष्ट्यादितः अद्यावधि पर्यन्तं सावन्दिनानां समूहानाम् अहर्गणमिति। तर्हि तेन अहर्गणेन किं साध्यते? मध्यम ग्रहः साध्यते। अतः अहर्गण अनुपातेन आनीतः साधितः ग्रहः भवति मध्यम ग्रहः। तदा तस्य कृते अनुपातः किमस्ति? अहर्गण संख्यायां ग्रहस्य युगीय संगुण्य युगीय कूदिनेन विभज्यते। यदि कल्पात्मकं भगणः अस्माकं पार्श्वे अस्ति तदा अहर्गण द्वारा अनुपातः पृथक् भवति। स अनुपातः कथम्? अहर्गणमानं गुणा कल्पीय भगणाः अनयोः अहर्गण मानस्य कल्पीय भगणेन संगुण्य कल्पीय कूदिनेन विभागः दीयते। तदा यदमानं भवति तद्मानं भवति मध्यम ग्रहस्य मानम्। अत्र शीघ्रोच्च साधनम् अहर्गण अनुपातेन शीघ्रोच्चस्य साधनं भवति। कथम्? अत्र अहर्गण भवति, अहर्गण संख्यायां ग्रहस्य शीघ्रोच्च भगणाः। तदा कल्पीय कूदिनेन कल्पीय भगणान् शीघ्रोच्च भगणान् संगुण्य कल्पीय कूदिनेन गुण विभागः दीयते। तदा तदा किं भवति? शीघ्रोच्च भवति। तदा यदि शीघ्रोच्च भवति तदा मध्यम ग्रहस्य शीघ्रकेन्द्रं मध्यम ग्रहस्य आधारेण शीघ्रकेन्द्रं प्राप्यते। अत्र शीघ्रकेन्द्रम् इज इक्वल टू शीघ्रोच्चम माइनस मध्यम ग्रह। जी समीचीनम्। अत्र इतोपि मया इतोपि चित्रं प्रेषितम्। अत्रापि शीघ्रोच्चस्य एव। एवमेव एतस्य आधारेणेव मन्दोच्चस्य अपि कर्तव्यम्। यत्र यत्र शीघ्र लिखितं तत्र तत्र मन्द लेखनीयम्। अत्र पश्यन्तु,
शीघ्रोच्च साधनम, पॉइंट नंबर 3, शीघ्रोच्च साधनम अत्र लिखितम, अत्र शीघ्र स्थाने मंद लेखनीयम। अरे शीघ्र की जगह मंद लिखिए। तदा अत्र आहर्गण अनुपातेन, अनुपाते अपि आहर्गण संख्या गुणा ग्रहस्य शीघ्रोच्च भगणाः, शीघ्रोच्च भगण की जगह मंदोच्च भगण लीजिए। तदा कल्प दिन संख्या से भाग करिए। तदा किम भवति, नहीं यहाँ तो शीघ्रोच्च भगण संख्या लिया है। अब मंद, यदि मंदोच्च से साधनम क्रियते तदा एतस्य स्थाने मंदोच्च भगण संख्या गृहीतव्या, अर्थात आहर्गण संख्या गुणा मंदोच्च भगणाः, कल्पीय मंदोच्च भगणाः। तदा कल्प उदिनेन विभागः दीयते, तदा यदमानं भवति तद् भवति शीघ्रोच्चमानम्, शीघ्रोच्चमानम्। एवमेव शीघ्र केंद्रम, शीघ्र केंद्र साधनाय शीघ्रोच्चम माइनस मध्यम ग्रह। यदि मध्यम केंद्र, मध्य केंद्र, मंद केंद्र से आनयनम यदि क्रियते तदा मंदोच्च माइनस मध्यम ग्रह। एवमेव प्रकारेण एतस्य ज्ञानं भवितुमर्हति। अयि भौमित्राणि, एतस्य ज्ञानाय, सम्यक् ज्ञानाय एव अग्रे गन्तुं शक्नुमः। मया अत्र अधिकः कालः स्वीकृतः, तस्य कारणमस्ति। वर्तते यदि एतेषां मध्यम मध्यम ग्रहाणां सम्यक् ज्ञानं नास्ति, मध्यम ग्रहाणां सम्यक् ज्ञानं नास्ति, आहर्गणस्य सम्यक् ज्ञानं नास्ति, तदा मध्यम ग्रहाणां स्थितिः न ज्ञातव्या। यदि मध्यम ग्रहाणां सम्यक् ज्ञानं नास्ति तदा मंद केंद्रस्य ज्ञानं न भवति। मंद केंद्रस्य ज्ञानाय शीघ्र केंद्रम, मंद केंद्रम इत्यस्य ज्ञानाय मंद प्रतिवित्तम शीघ्र प्रतिवित्तम तस्य ज्ञानं भवति। मंद प्रतिवित्तम शीघ्र प्रतिवित्तस्य ज्ञानाय ज्ञानेन मंदोच्च शीघ्रोच्चस्य ज्ञानं भवति। अतः अत्र किं कर्तव्यम्, साधनानां ज्ञानं सर्वादौ कर्तव्यम्। अत्र एतानि साधनानि मया उपस्थापयामि। इतः इतोपि कानिचन साधनानि इतोपि अपेक्षितानि, तानि अपि उपस्थापितानि। अद्य साधनानाम् उपस्थापनमेव करोमि। एकवारं अत्र पश्यन्तु, कर्कटे चत्वारि वृत्तानि अत्र स्थापितानि भवन्ति। अरे 4 सर्कल हमको करने हैं यदि भुजज्या कोटिज्या का ज्ञान करना है। श्री गुरुवे नमः। इसी को लगाओ, दिखाओ, दिख रहा है। अत्र चत्वारि वृत्तानि अत्र निर्मितानि। वस्तुतः मया षड् वृत्तानि निर्मितानि, तस्य अभिप्रायः अग्रे वक्ष्यामि।
अत्र पश्यन्तु, प्रथमे वृत्ते प्रथमपादः द्वितीय तृतीय चतुर्थ एवमेव चतुर्षु वृत्तेषु भवन्ति। अत्र उपरि यद् स्थानमस्ति तद् उच्चः नीचः सर्वेषु वृत्तेषु एवं कर्तव्यम्। उच्चः नीचः उच्चः नीचः एतेषां चतुर्णां चतुर्णां वृत्तानाम् उच्चस्थानानि अत्र अस्माभिः निर्दिष्टानि। यदि एषः उच्चः भवति, एषः उच्चः भवति मन्दोच्चः, तदा मन्दोच्चः भवति, अत्र भवति मध्यम ग्रहस्थानम्। यदि एषा वृत्त अस्माभिः कल्प्यते, यदि इसको हम मंदोच्च मान लें तो मंदोच्च और मध्यम ग्रह का अंतर होगा। यदि इसी वृत्त को हम शीघ्रोच्च मानेंगे तो शीघ्रोच्च का और मध्यम ग्रह का अंतर होगा। अभी हम इनको उच्च मानते हैं केवल, क्योंकि दोनों में समान स्थिति है। उच्चः उच्चः नाम मंदोच्चः शीघ्रोच्चः भी स्थानं पृथक् पृथक् अस्ति गणनायाः कृते, परन्तु केवल ज्ञानाय अयम् उपक्रमः मया स्थापितः। अत्र उच्चः अस्ति, अत्र भवति ग्रहस्थानम्, अत्र ग्रहस्थानम्, ग्रहस्थानम् अत्र कल्पितम्। तदा किं भवति, एतावत् अन्तरमस्ति उच्चग्रहयोः मध्ये। अत्र पश्यन्तु, एतावत् चापात्मकम् अन्तरम्, चापात्मकं नाम अंशात्मकं कला विकलात्मकम् अन्तरमस्ति। एतद् भवति केन्द्रम्। उच्चात् मध्यम ग्रह विशोधनेन भवति केन्द्रम्, मध्ये अन्तं भवति केन्द्रम्। एवमेव यदि अत्र ग्रहस्य स्थानं भवति तदा उच्चात् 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 मध्यम ग्रह यावत् भवति अन्तरं चापात्मकं तावदेव भवति अन्तरं भवति केन्द्रम्। एतस्य संज्ञा अपि भवति केन्द्रम्। अत्र पश्यन्तु, यदि मध्यम ग्रहस्य स्थानम् अत्र अस्माभिः कल्प्यते वा गण्यते, तदा इतः आरभ्य एतावत् पर्यन्तम् अन्तरं भवति, चापात्मकम् अन्तरं भवति केन्द्रम्। यदि अत्र ग्रहस्य स्थानम् अस्माभिः कल्प्यते वा गणनीयते, उच्चात् आरभ्य मध्यम ग्रह यावत् अन्तरं भवति केन्द्रम्। अनेन किं ज्ञायते, अनेन ज्ञायते यदि केन्द्रं त्रिभातः न्यूनं, त्रिभातः न्यूनं नाम उच्चात त्रिभा अंतर भवति। अरे 3 राशि यहीं तक हुई ना 90 डिग्री में, 30 अंश की एक राशि हुई, फिर यहां से यहां तक 6 राशि हो गई, यहां से यहां तक 9 हुई, यहां से यहां तक 12 राशि हुई। 12 हो गया। अनेन किं ज्ञायते केन्द्रम मध्यम ग्रह स्थानम प्रथमे पादे, ये तो ही प्रथम पाद की बाउंड्री यहां से यहां तक है, अतः प्रथम पादे मध्यम ग्रह। अत्र किमस्ति ग्रह स्थानम अत्र, तेन किं ज्ञायते द्वितीय पादे ग्रहस्य स्थानम्, यतो हि त्रिभाता अधिकं षड् राशितः न्यूनं स्यात्। एवमेव उच्चात् उच्चात् मध्यम ग्रह अत्र अस्ति, अतः तृतीय पादे ग्रहस्य स्थानम् अर्थात् षड् राशितः अधिकं 9 राशितः न्यूनं मानं केन्द्रस्य। अनेन किं ज्ञायते उच्चात् मध्यम ग्रह अत्र अस्ति, अतः यावत् अंतरमस्ति तावत् 9 राशितः अधिकम्। अरे जब उच्च में से मध्यम ग्रह को घटाया तो 9 राशि से ज्यादा अंतर आया। अतः अनेन किं ज्ञायते चतुर्थे पादे, अनेन तृतीय पादे, अनेन द्वितीय पादे, अनेन प्रथम पादे केन्द्रम्। केन्द्र स्थानं प्रथमे पादे अस्ति, द्वितीय पादे अस्ति, तृतीय वा चतुर्थे, तस्य ज्ञानम् अनेन भवति।
तदा कथं कर्तव्यम् अत्र पश्यन्तु। यदि प्रथमपादे यदि ग्रहः अस्ति तदा किं कर्तव्यं? तदा सर्वादौ अत्र बन्दोच्च शीघ्रोच्च, मन्दोच्च शीघ्रोच्च इत्यस्य आधारेण केन्द्रस्य ज्ञानं भवति। कथं? माइनस मध्यम ग्रह, मंदोच्च माइनस मध्यम ग्रह बराबर मंद केंद्रम। मंदोच्च माइनस मध्यम ग्रह मंद केंद्रम, शीघ्रोच्च माइनस माइनस मध्यम ग्रह शीघ्र केंद्रम। शीघ्र केंद्र। हाँ, स्पष्टं न वा? आम्। अग्रे किं भवति? अग्रे भवति यदि केन्द्रस्य अन्तरं, यदि केन्द्रं यदि केन्द्रं यदि केन्द्रं केन्द्रं द्वितीय त्रिराशितः त्रिराशितः न्यूनं स्यात्। अरे दो पांव। अब रामायण में, रामायणे रामायणे किम? रामायणे रामायणे यदा रावणः यदा मोक्षं मोक्ष पार्श्वे यदा अस्ति, अर्थात् मृत्यु निकटे यदा रावणः अस्ति, तदा तस्मिन् समये भगवता रामेण किम् उक्तं? भगवता रामेण उक्तं लक्ष्मणः राजनीतेः ज्ञानाय एतेषां पार्श्वे गच्छतु, यतो हि राजनीति इत्यस्य सर्वाधिक ज्ञानी वर्तते रावणः एव। तर्हि कथं राज्यस्य पालनं भवति, प्रजायाः पालनं कथं भवति? यतो हि कृषि इत्यस्य आदिमः श्रेष्ठा यः अस्ति स एव रावणः इति श्रुतमेव। तर्हि तस्य कुत्रचित् प्रमाणमपि प्राप्यते। तर्हि मम पार्श्वे नास्ति, मम जातकः ज्येष्ठपुत्रः पार्थशर्मा, तस्य नाम वास्तविकरूपेण मया पृथुयशः, यशः वरामिहिरस्य सुपुत्रस्य। भवान् एव वरामिहिरः। कल्प्यते एव। न वास्तविकता एव वास्तवम्। तर्हि पृथुयशः इत्युक्ते पार्थः, मम सुपुत्रः पार्थः एकवारं मम सकाशे आगत्य वदति स्म कि पापाजी, महोदयः उक्तवती कृषि इत्यस्य श्रेष्ठा रावणः, रावणेन एव कृषि आरब्धा, ततः प्राक् वनस्पति तु आसीत्, परन्तु सस्य रूपेण तस्य ज्ञानं न आसीत्। डिस्कवरर कः आसीत्? रावणः एव। अतः फसलानां वा कृषिकर्मणि सर्वादौ यः रतः आसीत् स रावणः एव इति महोदयाः पाठितः। तर्हि मम जातकः यदा, यतो हि सः DAV मध्ये पठति, DAV मध्ये ये केऽपि विषयाः पाठ्यन्ते ते प्रामाणिकाः एव। तेषां पार्श्वे यदि प्रमाणं नास्ति तदा ते न वदन्ति इति मया भावयामि, मया चिन्तयामि। अत्र यदि प्रथमपादे यदि ग्रहस्थानं भवति तदा गणना कथं, द्वितीयपादे कथं, तृतीयपादे कथं, चतुर्थपादे च कथं गणना कर्तव्या, तस्य समाधानम् अत्र मया उपस्थाप्यते। एतस्य सम्यक् ज्ञानाय उच्चस्य ज्ञानं भवेत्, मध्यम ग्रहस्य ज्ञानं भवेत्, शीघ्रोच्च मंदोच्चस्य ज्ञानं भवेत्। तदा किं भवति? तदेव
सत्यतायाः ज्ञानं भवितुमर्हति। अत्र पश्यन्तु एकवारं चित्रेण पुनः उपस्थापयामि। सागर जी कह रहे हैं गुरुजी चित्र से ही समझाइए, गप से नहीं समझ में आएगा। तो नहीं तो मैं सो जाऊंगा, फिर मत कहिएगा कि सो गया है। अत्र पश्यन्तु अत्र अनेन किं ज्ञायते, अनेन चित्रेण ज्ञायते यत् मध्यम ग्रहस्थानं प्रथमपादे, अनेन ज्ञायते मध्यम ग्रहस्य स्थानं द्वितीयपादे, अनेन ज्ञायते मध्यम ग्रहस्य स्थितिः भवति तृतीयपादे, अनेन ज्ञायते मध्यम ग्रहस्य स्थितिः वर्तते चतुर्थे पादे। यदि प्रथम पादे ग्रहस्य स्थितिः वर्तते, द्वितीय पादे स्थितिः वर्तते, तृतीय पादे स्थितिः वर्तते, चतुर्थ पादे स्थितिः वर्तते, तदा भुजज्याका कोटिज्याका भुजांशाः के कोट्यंशाः के तद विषयकं ज्ञानम् उपस्थापयामि। अत्र पश्यन्तु उच्चात् मध्यम ग्रह यावत यदि अंतरम त्रिभात न्यूनम, अरे 3 राशि से कम है कि नहीं, तदा अब Yes. अत्र चिह्नम, अत्र रावणस्य उदाहरणं किमर्थं मया उपस्थापितं, तदा रामः वदति लक्ष्मणः यत्र रावणस्य शिरः यत्र आसीत् तत्र गत्वा लक्ष्मणः वदति स्म राजनीतेः ज्ञानं ददातु भो लङ्केशः, राजनीतेः ज्ञानं ददातु। तदा रामः पुनः वदति ज्ञान प्राप्त्यर्थं तत्र शिरस्य पार्श्वे मा भवेत्, यतोहि ज्ञान प्राप्तेः इच्छा वर्तते, तदा यत्र चरणः अस्ति, यत्र तत्रैव। चरणौ तत्र गत्वा एव प्रष्टव्यम्। अतः अत्र चरणद्वयम्, अत्र अनेन एतस्य चिह्नस्य आधारेणेव बृहद्कः लघुकः तस्य ज्ञानं भवति। अब मैं तो ऐसे ही पता लगाता हूं, जहां पे 2 टांग है वो बड़ा है। अब समझने के लिए आपके लिए भी हो जाएगा। इस चिन्ह से क्या पता चला कि ये चोंच जहां छोटा है और ये 2 टांग जहां बड़ा है, अर्थात केंद्र यदि 3 राशि से छोटा हो, केंद्र 3 राशि से केंद्र कैसे आए, मध्यम ग्रह को घटाया तो मध्यम मन ग्रह माइनस हाँ शिखरोच्च माइनस मध्यम ग्रह बराबर केंद्रम, मंदोच्च माइनस मध्यम ग्रह मंद केंद्र त्रिराशितः न्यूनम स्यात् तदा प्रथम पादे, तदा किं भवति एतद् स्थिति, तदा एतस्य लम्बः क्रियते, एतद् भवति भुजांशः, भुजांशः भवति, एतद् भवति भुजांशः, एतस्य अपरनामत्र भवति गतांशः। गतांश का मतलब बीता हुआ, क्योंकि यहां से यहां तक बीत लिया है। तदा एतद् यद् अवशिष्टं तस्य ज्ञानं द्वितीयावृत्तौ कुर्मः। तदा अत्र किं क्रियते, अत्र मध्यम ग्रह स्थानम् उच्चात् एतावत् अंतरम् एतावत् केंद्रम्, तदा इतः आरभ्य एतावत् भवति प्रथम पादे, तदा प्रथम पादम विशोधनीयम्। अब यहां से यहां तक जब निकाला तो लगभग 5 राशि का अंतर हुआ। 5 राशि में 3 राशि निकाल दो, क्योंकि 3 राशि तो पहले पाद की है। वो कह रहा है कि मेरी गणना हो चुकी, मेरी छोड़ दो, अपनी अपनी करो। तो द्वितीय न शृणोमि महोदय। यदि केंद्रम त्रिराशिः त्रिराशयः त्रिराशितः अधिकः केंद्रम
ये त्रिराशितः अधिकः षड्राशितः न्यूनं स्यात् अत्र पश्यन्तु एतस्य अभिप्रायः किम् त्रिराशितः अधिकः भवति केन्द्रम् अत्र षड्राशि अधिकः अर्थात षड्राशितः न्यूनम त्रिराशितः अधिकम स्यात्। एक फिल्म देखी थी मैंने उसमें एक प्रेम चोपड़ा एक डायलॉग बोलता है। एक्चुअली में प्रेम चोपड़ा का किसी से नाजायज संबंध रहता है उससे एक संतान उत्पन्न हुई और वह उसको औरत को तो मार देता है परंतु उसकी लड़की प्रयास करती है कि प्रेम चोपड़ा को मार दे। तो वह प्रेम चोपड़ा एक डायलॉग कहता है उसको तुम अपनी माँ से ज्यादा चतुर हो लेकिन अपने पिता से कम। तो यहाँ पर भी ऐसे है केन्द्रम त्रिभातः अधिकः अधिक है षड्भातः न्यूनं स्यात् तदा न्यूनं से। तदा किं भवति द्वितीय पादे तस्य स्थिति तदा तदा इतः आरभ्य एतावत् पर्यन्तं गतांशाः अत्र गतांशाः ये भवन्ति ते भवन्ति कोट्यंशाः। अब प्रथम पाद में गतांश भुजांश हैं द्वितीय पाद में जो गतांश है बीते हुए अंश हैं वो क्या है कोट्यंश हैं। अब तीसरे पाद में आओ तीसरे पाद में क्या हुआ 6 राशि से ज्यादा है और 9 से कम है अर्थात यहाँ पे क्या बनाएंगे षड्राशय अधिकम अधिकम केंद्रम नवराशितः ततः न्यूनं स्यात् तदा किमस्ति यदि केंद्रम षड्राशितः अधिकम नवराशितः न्यूनं स्यात्। नवराशि से कम कैसे क्योंकि 2 टांगे 9 की ओर है यानी 9 बड़ा है केंद्र से और केंद्र बड़ा है 6 से अर्थात 6 राशि से ज्यादा केंद्र का मान है और 9 से कम है। तो इससे पता चला कि तृतीय पादे तस्य स्थिति वर्तते। अतः इतः आरभ्य एतावत् पर्यन्तम अस्ति गतांशः क्योंकि 6 राशियों की तो गणना हो चुकी अब 6 से 9 के बीच में जहां स्टेबल हुआ है ग्रह उसकी गणना हमको करनी है यहां से यहां तक गतांश हुए। अब ये गतांश यूं हुए अब इनकी जा ये जा निकालेंगे। अब यहाँ पर ये क्या किया था इनकी जा ये निकाली ऐसे। अब यहाँ ये गतांश है इनकी जा यहाँ ये गतांश था इनकी जा यहाँ फिर ये गतांश हुआ इनकी जा ये क्या हो गए गतांश इसी को भुजांश भी कह देंगे। थोड़ा सा और ध्यान लगा लो बेटा आलस न दिखाओ। अब तीसरा चीज जो है अत्र का स्थिति अत्र किमस्ति नवराशितः अधिकः केंद्रम द्वादश राशितः न्यूनम तदा यदि केंद्रम नवराशितः अधिकम षड्राशितः न्यूनम स्यात् तदा किमस्ति तदा गतांशा के भवन्ति इतः आरभ्य एतावत् पर्यन्तम 9 राशियों का तो गणना हो चुकी है उनको निकालो केंद्र में से 9 राशि निकालो क्योंकि 9 राशि से ज्यादा है 3 राशि से ज्यादा है क्या नहीं है तो केंद्र को ही गणना के लिए प्रयोग करना है। यदि 3 राशि से ज्यादा है 6 से कम है तो 3 राशि निकालो उसमें से क्योंकि गणना एक ही पाद की होगी। यदि तीसरे पाद में है तो 6 राशियां निकालो। कैसे पता चलेगा तीसरे पाद में केंद्र का डिग्री का राशि अंश का मान 6 से ज्यादा होगा 9 से कम होगा तो तीसरे में तो 6 राशि उसमें से निकालो। यदि केंद्र से मानम नवराशितः अधिकम द्वादश राशितः न्यूनम स्यात् तदा नवराशयः विशोध्यन्ते तदा एतावत् मानम् अस्माभिः प्राप्यते। तदा अत्र किमस्ति एतावत् पर्यन्तम् अत्र षड्राशितः अधिकः मानम् अधिकं मानम् नवराशितः अधिकं मानम् यावत् भवति तावदेव भवति गतांशः।
गतांशः अत्र किं भवति कोट्यंशः। अत्र पश्यन्तु प्रथमपादे गतांशाः भुजांशाः तृतीयपादेपि गतांशाः भुजांशाः। यहाँ भी पहले में और तीसरे में समान है, गतांशी भुजांश है, परंतु द्वितीय पादे गतांशाः कोट्यंशाः चतुर्थे पादेपि गतांशाः कोट्यंशाः। अब जो गतांश से बच गया एक उस पाद में, अब बचा क्या, यहां से यहां तक बच गया। अब इसमें यहां से यहां तक बच गया, ये ये बचा। अब इसमें ये बच गया, इसमें ये बच गया। अब यहां से यहां तक ये क्या हो गया, कोट्यंश। कोट्यंश की पहचान है, खड़ी लाइन जब होगी तो कोट्यंश है। ये देखो खड़ी लाइन, यहाँ भी खड़ी लाइन, और यदि इसी को क्या क्या बोलते हैं, परपेंडिकुलर। परपेंडिकुलर जी, परपेंडिकुलर, लंबवत 90 डिग्रीज 90 डिग्री। और यदि लेटी हुई लाइन है, ऐसे है, तो उसको भुज कहते हैं, भुजज्जा कहते हैं। आधार बेस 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 लाइन कह सकते हो बेस उसकी। और एडजेसेंट, जी, हॉरिजॉन्टल लाइन भी इसको कह सकते हो, हॉरिजॉन्टल। हाँ, यानी वृत्ति की तरह समानांतर। अब अत्र किम अस्ति, वृत्तस्य प्रथम पादे गतांशाः भुजांशाः भवन्ति, गम्यांशाः कोट्यंशाः। इसको गम्यांश बोलेंगे। गम्यांश यानी जो भोगने थे। प्रथम पादे, सागर बोलो एक बार, प्रथमे पादे गतांशाः भुजांशाः गम्यांशाः कोट्यंशाः। द्वितीय पादे गतांशाः कोट्यंशाः गम्यांशाः भुजांशाः गम्यांशाः भुजांशाः। ये भोगने वाले हैं, ये गम्यांश हुए, ये भुजांश है क्योंकि लेटी हुई लाइन है। अब प्रथम पाद में क्या, द्वितीय पाद में क्या है, गतांशाः कोट्यंशाः गम्यांशाः भुजांशाः। एवमेव तृतीय पादे, द्वितीय पादे गतांशा के भुजांशा भवन्ति, और गम्यांशा के गम्यांशा भवन्ति कोट्यंशाः। ये देखो लंब की तरह खड़ी है ना लाइन, ये लंब की तरह है, इसीलिए ये कोटि है, कोट्यंश हुए। चतुर्थे पादे पश्यतु, ये इता आरभ्य एतावत् पर्यन्तं गतांशाः कोट्यंशाः भवन्ति, क्योंकि लंब की तरह है। एते के इतः आरभ्य एतावत् पर्यन्तं गम्यांशाः, एतद् भवति भुजांशाः। अनेन प्रकारेण गतांशानां भुजांशानां ज्ञानं भवितुमर्हन्ति। अत्र मया केवल चित्र चित्रद्वयम् अत्र अवशिष्टं स्यात्। पकड़ो एक बार। अब हम पढ़ लग रहे हैं। अब अत्र ग्रहस्थानम्, अत्र ग्रहस्थानम्। अत्र केवल भुजज्जायाः उपस्थापनम् उपस्थापयामि। प्रथमे पादे, द्वितीय पादे, तृतीय पादे, चतुर्थ पादे कथं भवति, प्रथम पादे, द्वितीय पादे, तृतीय पादे, चतुर्थ पादे कथं भवति। अत्र गतांशाः, अत्र भवति गम्यांशाः, एतावत् भवति गतांश, एतावत् भवति गतांश। अत्र गतांशानां ज्या कोटिज्या,
अत्र भवति। अत्र पश्यन्तु, तृतीयपादे चतुर्थपादे च कथं। तृतीयपादे गतांशानां ज्या इतः आरभ्य 6 राशि से ज्यादा है, जितना ज्यादा है वही हो गया भुजांश। और यहाँ पर चतुर्थ पाद में फिर वैसे ही जितना भोगे जाने वाला है वो यहां से यहां तक बीत लिया, यहां से यहां तक भोगे जाना है, यहां से यहां तक फिर बीत लिया, यहां से यहां फिर भोगे जाना बचा है। तो पहले और तीसरे पाद में बीते हुए मान जिसको कहते हैं गतांश, गतांश को ही भुजांश कहेंगे। जबकि दूसरे और चौथे पाद में गम्यांश यानी भोगे जाने वाला, ये भी भोगे जाना है क्योंकि इतना इतना बीता है, गम्यांश को ही भुजांश कहेंगे। और चतुर्थ में भी उसी प्रकार जो गम्यांश है ये भोगा जाना है क्योंकि यहां से यहां तक बीत चुका है, तो इसको भी भुजांश कहेंगे। ये भुजांश को प्रदर्शित कर दिया। अब कोट्यांश देख लो। अब पहले पाद में क्या है, इतना इतना गतांश हुआ, इसको तो भुजांश कह दिया। अब यहां से यहां तक भोगना है, इसको गम्यांश कहा यानी कोट्यांश हो गया। पहले पाद में कोट्यांश ही कोट्यांश कोट्यांश गम्यांश है। दूसरे पाद में इतना इतना बीत लिया, इतना भोगना है। तो क्या हुआ, द्वितीय पादे किमस्ति गम्यांश गम्यांश गम्यांशा भुजांशाः। भुजांशः। परंतु ये तो गलत मैं उपस्थापन कर गया क्योंकि कोट्यांश बता रहा था केवल। प्रथम पादे गम्यांशाः, गम्यांशा के गम्यांशाः कोट्यांशाः, यही कोट्यांश है। द्वितीय पाद में गतांशी कोट्यांश है, ये यहां से यहां तक बीता है, यही क्या है, गतांश है। और इसी को कोट्यांश कहा। तृतीय पाद में क्या, तृतीय पादे किमस्ति, तृतीय पादे पुनः गम्यांशाः, गम्यांशाः गम्यांशाः कोट्यांशाः। चतुर्थे पादे किमस्ति, इतः गम्यांशा ये भवन्ति ते एव कोट्यांशाः। अर्थात किं भवति, अत्र पश्यन्तु, अत्र पश्यन्तु, प्रथमे पादे गतांश भुजांश गम्यांश कोट्यांश। द्वितीय पादे किम गतांश भवति कोट्यांश गम्यांश भवति भुजांश। तृतीय पादे गतांश भवति भुजांश गम्यांश भवति कोट्यांश। एवमेव चतुर्थे पादे किमस्ति, गतांश भवति कोट्यांश गम्यांश भवति भुजांश। अत्र भुजांशानां ज्या भुजज्या कोट्यांशानां ज्या कोटिज्या। अत्र भुजांशस्य उपस्थापनमपि मया दृष्टम्, उपस्थापितम्, कोट्यांशानां उपस्थापनमपि कृतम्। भुजज्यायाः ज्ञानमपि कथं भवेत् तदपि मया उपस्थापितम्। कोटिज्यायाः ज्ञानं कथं भवति तदपि मया उपस्थापितम्। अनेन प्रकारेण तर्हि केवल भुजज्यायाः कृते कथं गणना क्रियते, अवरितस्य प्रथम पादे यदि ग्रहस्थानमस्ति तदा गतांशाः भुजांशाः, यदि केंद्रम द्वितीय पादे अस्ति अर्थात मध्यम ग्रहस्य स्थानं द्वितीय पादे तदा गम्यांशाः भुजांशाः। यदि मध्यम ग्रह तृतीय पादे अस्ति, तृतीय पादे यदि मध्यम ग्रह अस्ति वा बंद केंद्रम अस्ति तदा गतांशाः भुजांशाः। यदि चतुर्थे पादे यदि ग्रहस्य स्थानम् अस्ति तदा गम्यांशाः भुजांशाः भवन्ति।
भुजांशाः प्रथमे तृतीये च पादे च गतांशाः भुजांशाः, द्वितीये चतुर्थे पादे च गम्यांशाः भुजांशाः। एवमेव कोट्यंशानां ज्ञानं ततः विपरीतं भवति। प्रथम पादे गम्यांशानां ज्या कोट्यंशा, द्वितीय पादे गतांशानां ज्या कोट्यंशाः, तृतीय पादे गम्यांशानां ज्या कोटिज्या, चतुर्थे पादे गम्यांशानां ज्या गतांशानां ज्या। अत्र मया त्रुटियुक्ता लिखिताः, अत्र गतांशाः लेखनीयाः। प्रमादेन त्रुटिरियम् आसीत्। अत्र गतांशानां ज्या किं भवति, कोट्यंशाः। अर्थात् निष्कर्षत्वेन किं भवति, प्रथमे तृतीये पादे गम्यांशानां ज्या कोट्यंशा भवन्ति। कोट्यंशा गम्यांशाः भवन्ति कोट्यंशा, कोट्यंशानां ज्या कोटिज्या। द्वितीये चतुर्थे च पादे किमस्ति, द्वितीय चतुर्थे च पादे गतांशानां ज्या कोट्यंशा, गतांशा भवन्ति कोट्यंशा, कोट्यंशानां ज्या कोटिज्या। एवमेव चतुर्थे पादे गतांशा भवन्ति कोट्यंशा, कोट्यंशानां ज्या गतांशानां ज्या कोट्ज्या भवति, कोटिज्या भवति। अनेनैव प्रकारेण कोटिज्यायाः ज्ञानं भुजज्यायाः ज्ञानम् अस्माभिः क्रियते। एतावत् पर्यन्तं यदि अस्माकं पार्श्वे यद् ज्ञानम् अस्ति तद् ज्ञानं वर्तते, एतावत् पर्यन्तम् अस्माभिः यद् किमपि श्रुतं यदि तस्य ज्ञानं भवति तदेव स्पष्टाधिकारस्य प्रयोजनम् अस्माकं मनसि आयाति। अन्यथा स्पष्टग्रहाणां साधनस्य ज्ञानं कदापि भवितुं नार्हति। यदि साधनस्य ज्ञानं न भवति तदा कथं सिद्धिः भवेत्। अतः साधनानां ज्ञानम् अपेक्षितमेव इति धिया यानि साधनानि स्पष्टग्रहाणां कृते अपेक्षितानि तेषाम् उपस्थापनम् अद्य मया पुनः केचन विषयाणां पुनः पुण्येन निष्पेषणमस्ति। केचन विषयाणां नूतनानां विषयाणाम् आविष्करणं यथा सूर्यसिद्धान्ते अस्ति तस्य अनुपालनं कृत्वा मया किञ्चित् उपस्थापितम्। अत्र आहत्य केषां विषयाणां ज्ञानं भवति, भुजांशानां कोट्यंशानां ज्ञानं भवेत्, भुजज्यायाः कोटिज्यायाः ज्ञानं भवेत्। प्रथमे द्वितीये तृतीये चतुर्थे पादे च गणना कथं कर्तव्या तस्य ज्ञानं भवेत्। तर्हि केन्द्रस्य ज्ञानं मन्दकेन्द्रशीघ्रकेन्द्रस्य ज्ञानं भवेत्। मन्दकेन्द्रशीघ्रकेन्द्रस्य ज्ञानाय मध्यम ग्रह मंदोच्च शीघ्रोच्चस्य ज्ञानम् अस्ति, तस्य ज्ञानं भवेत्। अतः आहत्य सर्वादौ आहरगणस्य ज्ञानं, तदनन्तर मध्यम ग्रहस्य ज्ञानं, तदनन्तर उच्च शीघ्रोच्च मंदोच्चस्य ज्ञानं, तदनन्तर मन्दकेन्द्र शीघ्रकेन्द्रस्य ज्ञानं, तदनन्तर भुजज्यायाः गतांशानां गम्यांशानां ज्ञानं, तदनन्तर प्रथमे द्वितीये तृतीये चतुर्थे पाद विशेषेण भुजांशानां कोट्यंशानां ज्ञानं, तदनन्तर भुजज्यायाः कोटिज्यायाः ज्ञानम् अस्माभिः क्रियते। अनेनैव प्रकारेण एतेषां विषयाणां ज्ञानं यदि अस्माकं पार्श्वे अस्ति तदैव अग्रे गन्तुं शक्नुमः। स्पष्टग्रहाणां सम्यक् ज्ञानं भवितुमर्हन्ति। ग्रहाणाम् उच्चस्थानानि यथा भवन्ति तद्विषयकचित्रमपि प्रेषितं। ग्रहाणां पादस्थानानि कानि कुत्र सन्ति तद्विषयकं चित्रमपि प्रेषितं। ग्रहाणां शीघ्रोच्चस्थानानि कुत्र तद्विषयकं चित्रमपि मया प्रेषितम्। एतावत् पर्यन्तम् अत्रैव विरम्यते। हरि ओम्। सहना भवतु सहनौ वीर्यं तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ पूर्णमदः पूर्णमिदं
पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। सर्वेभ्यो नमो नमः। श्वः मिलामः।